सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीम् आपीनवक्षोरुहाम् पाणिभ्यामलिपूर्णरत्नचषकम् रक्तोत्पलम् बिभ्रती सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिका। अरुणां करुणां तरङ्गिताक्षीं धृतपाशाङ्कुश पुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानी। ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षिं हेमाभां पीतवस्त्रां करकलितलसद्देम पद्माम्बराङ्गी। सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्री। सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्दहसितेक्षणां सचरशापपाशाङ्कुशाम् अशेषजनमोहिनीं अरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिका। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूर मज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नाग सौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्गाभ मृगनाभिविशेषका वदनस्मरमाङ्गल्य गृहतोरणचिल्लिका वक्त्रलक्ष्मी परिवाह चलन्मीनाभलोचना नवचम्पकपुष्पाभ नासादण्डविराजिता ताराकान्ति तिरस्कारी नासाभरणभासुरा कदम्बमञ्जरी क्लुप्त कर्णपूरमनोहरा ताटङ्गयुगलीभूत तपनोडुपमण्डला पद्मरागशिलादर्श परिभाविकपोलभूः नवविद्रुमबिम्बश्री न्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोद समाकर्षि दिगन्तरा निजसल्लापमाधुर्य विनिर्भर्सित कच्छपी मन्दस्मित प्रभापूरमज्जत्कामेश मानसा। अनाकलित सादृश्य चिबुक श्री विराजिता कामेश बद्ध माङ्गल्य सूत्र शोभित कन्धरा कनकाङ्गद केयूर कमनीय भुजान्विता रत्नग्रैवेय चिन्ताकलोल भुक्ता फलान्विता कामेश्वर प्रेम रत्न मणिप्रतिपणस्थनी नाभ्यारबाल रोमालिलता फलकुचद्वयी लक्ष्य रोमलता धारता समुन्नेय मध्यमा स्तनभारदलन्मध्य पट्टबन्धवलित्रया अरुणारुण कौसुम्भ वस्त्रभास्वत्कटितटी रत्नकिङ्किणिकारम्य रशनादामभूषिता कामेश ज्ञात सौभाग्य मार्दवोरुद्वयान्विता माणिक्य मुकुटाकार जानुद्वय विराजिता इन्द्रगोप परिक्षिप्त स्मरदूढा भजङ्घिका गूढगुल्फा कूर्मपृष्ठ जयिष्णु प्रपदान्विता नखदीधिति सञ्चन्न न मज्जनतमो गुणा पदद्वय प्रभाजाल पराकृत सरोरुहा सिञ्जान मणिमञ्जीर मण्डित श्रीपदाम्बुजा मराली मन्दगमना महालावण्य शेवधिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरु मध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणि गृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधा सागर मध्यस्था कामाक्षी कामदायिनी देवर्षि गणसङ्घात स्तूयमानात्मवैभवा भण्डासुरवधोद्युक्त शक्तिसेना समन्विता सम्पत्करी समारूढ सिन्धुरव्रज सेविता अश्वारूढाधिष्ठिताश्व कोटि कोटि विरावृता चक्रराजरथारूढ सर्वायुध परिष्कृता गेय चक्ररथारूढ मन्त्रिणी परिसेविता गिरिचक्ररथारूढ दण्डनाथा पुरस्कृता ज्वाला मालिनिका क्षिप्त वह्नि प्राकार मध्यगा बण्ड सैन्यवधोद्युक्त शक्ति विक्रम हर्षिता नित्या पराक्रमाटोप निरीक्षण समुत्सुका भण्डपुत्र वधोद्युक्त बाला विक्रम नन्दिता मन्त्रिण्यम्बा विरचित विषङ्गवदतोषिता विशुक्र प्राणहरण वाराही वीर्यनन्दिता कामेश्वर मुखालोक कल्पित श्री गणेश्वरा महागणेश निर्भिन्न विग्रयन्त्र प्रहर्षिता भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्र वर्षिणी कराङ्गुलि नखोत्पन्न। नारायण दशाकृतिः महापाशुपतास्त्राग्नि निर्दग्धासुर सैनिका। कामेश्वरास्त्र निर्दग्ध सभण्डासुर शून्यका ब्रह्मोपेन्द्र महेन्द्रादि देव संस्तुत वैभवा। हर नेत्राग्नि सन्दग्ध काम सञ्जीवनौषधिः श्रीमद्वाग्भव कूटैक स्वरूप मुख पङ्कजा। कण्डाधः कटिपर्यन्त मध्यकूटस्वरूपिणी शक्तिकूटैकतापन्न कट्यधो भागधारिणी। मूलमन्त्रात्मिका मूलकूटत्रय कलेबरा कुलामृतैकरसिका कुलसङ्केतपालिनी। कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचार तत्परा। मूलाधारैक निलया ब्रह्मग्रन्थि विभेदिनी मणिपूरान्तरुदिता विष्णुग्रन्थि विभेदिनी। आज्ञाचक्रान्तरालस्था रुद्रग्रन्थि विभेदिनी सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी। तडिल्लता समरुचिः षट्चक्रोपरि संस्थिता महाशक्तिः कुण्डलिनी विसतन्तु तनीयसी। भवानी भावनागम्या भवारण्यकुठारिका भद्रप्रिया भद्रमूर्तिः भक्तसौभाग्यदायिनी। भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी। शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना शाकोदरी शान्तिमती निराधारा निरञ्जना। निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा। नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा। निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा नीरागा रागमथनी निर्मदा मदनाशिनी। निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममताहन्त्री निष्पापा पापनाशिनी। निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निस्संशया संशयघ्नी निर्भवा भवनाशिनी। निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा। निस्तुला नीलचिकुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा। दुःखहन्त्री सुखप्रदा। दुष्टदूरा दुराचारशमनी दोषवर्जिता सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी। सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया। महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारतिः। महाभोगा महैश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महाभैरवपूजिता। महेश्वर महाकल्प महाताण्डव साक्षिणी महाकामेश महिषी महात्रिपुर सुन्दरी। चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटि योगिनी गणसेविता। मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा चारुरूपा चारुहासा चारुचन्द्रकलाधरा। चराचर जगन्नाथा चक्रराजनिकेतना पार्वती पद्मनयना पद्मरागसमप्रभा। पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी चिन्मयी परमानन्द विज्ञानघनरूपिणी। ध्यानध्यातृध्येयरूपा धर्माधर्मविवर्जिता विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। संहारिणी रुद्ररूपा तिरोधानकरीश्वरी सदाशिवानुग्रहदा पञ्चकृत्यपरायणा। भानुमण्डलमध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभ सहोदरी। उन्मेष निमिषोत्पन्न विपन्न भुवनावली सहस्रशीर्षवदना सहस्राक्षी सहस्रपात्। ब्रह्मकीट जननी वर्णाश्रम विधायिनी निजाज्ञारूप निगमा। पुण्या पुण्यफलप्रदा। श्रुतिसीमन्तसिन्दूरीकृत पादाब्जधूलिका सकलागमसन्दोह शुक्तिसम्पुटमौक्तिका। पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिकानादिनिधना हरिब्रह्मेन्द्र सेविता। नारायणी नादरूपा नामरूपविवर्जिता ह्रीङ्कारी ह्रीमती हृद्या हेयोपादेयवर्जिता। राजराजार्चिता राज्ञी रम्या राजीवलोचना रञ्जनी रमणीरस्य रणत्किङ्किणि मेखला। रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसघ्नी रामा रमणलम्पटा। काम्या कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगदीकन्दा करुणारससागरा। कलावती कलालापा कान्ता कादम्बरी प्रिया वरदा वामनयना वारुणी मदविह्वला। विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी विधात्री वेदजननी विष्णुमाया विलासिनी। क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धिविनिर्मुक्ता क्षेत्रपालसमर्चिता। विजया विमला वन्द्या वन्दारुजनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी। भक्तिमत्कल्पलतिका पशुपाशविमोचिनी संहृता शेषपाषण्डा सदाचारप्रवर्तिता। तापत्रयाग्निसन्तप्त समाह्लादन चन्द्रिका तरुणी तापसाराध्या तनुमध्या तमोपहा। क्षितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी स्वात्मानन्दलवीभूत ब्रह्माध्यानन्द सन्ततिः। परा प्रत्यक्षितिरूपा पश्यन्ती परदेवता मध्यमा वैखरी रूपा भक्तमानसहंसिका। कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता। ओड्डाणपीठनिलया बिन्दुमण्डलवासिनी रहोयागक्रमाराध्या रहस्तर्पणतर्पिता। सद्यप्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवतायुक्ता षाड्गुण्य परिपूरिता। नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्या षोडशिकारूपा श्रीकण्डार्धशरीरिणी। प्रभावती प्रभारूपा। प्रसिद्धा परमेश्वरी। मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी। व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी। महाकामेशनयन कुमुदाह्लादकौमुदी। भक्तहार्दतमोभेद भानुमद्भानुसन्ततिः। शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी। शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता। अप्रमेया स्वप्रकाशा मनोवाचामगोचरा। चिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका। गायत्री व्याहृतिः सन्ध्या द्विजवृन्दनिषेविता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता। निस्सीम महिमा नित्ययौवना मदशालिनी। मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः। चन्दनद्रवदिग्धाङ्गी चाम्बेय कुसुमप्रिया। कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी। कुलकुण्डालया कौलमार्गतत्परसेविता। कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिर्धृतिः। शान्तिः स्वस्तिमति कान्तिर्नन्दिनी विघ्ननाशिनी। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी। मालिनी हंसिनी माता मलयाचलवासिनी। सुमुखी नलिनी सुभ्रूः शोभना सुरनायिका। कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता। सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। विशुद्धिचक्रनिलया आरक्तवर्णा त्रिलोचना। खड्वाङ्गादिप्रकरणा वदनैकसमन्विता। पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी। अमृतादिमहाशक्ति संवृता डाकिनीश्वरी। अनाहताब्जनिलया श्यामा भावदनद्वया। दंष्ट्रोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता। कालरात्र्यादिशक्तौ घवृता स्निग्धौदनप्रिया। महावीरेन्द्रवरदा राकिण्यम्बा स्वरूपिणी। मणिपूराब्जनिलया वदनत्रय संयुता। वज्रादिकायुधोपेता डामर्यादिभिरावृता। रक्तवर्णा मांसनिष्ठा गुडान्नप्रीतमानसा। समस्तलोकपूजिता। समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी। स्वाधिष्ठानाम्बुजगदा चतुर्वक्त्र मनोहरा शूलाद्यायुध सम्पन्ना पीतवर्णातिगर्विता। मेदोनिष्ठा मधुप्रीता बन्धिन्यादिसमन्विता दध्यन्नासक्तहृदया काकिनी रूपधारिणी। मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थि संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता। मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। मध्या संस्था हंसवती मुख्यशक्ति समन्विता हरिद्रानैकरसिका हाकिनी रूपधारिणी। सहस्रदल पद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी। सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी। स्वाहा स्वधामतिर्मेधा श्रुतिस्मृतिरनुत्तमा। पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धमोचनी बर्बरालका। विमर्शरूपिणी विद्या वियदादि जगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्षनिषेविता। ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी। नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी। पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपालसा मत्ता मातृका वर्णरूपिणी। महाकैलासनिलया मृणालमृदुदोर्लता महनीया दयामूर्तिर् महासाम्राज्यशालिनी। आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका। कटाक्षकिङ्करीभूत कमला कोटिसेविता शिरस्थिता चन्द्रनिभा भालस्तेन्द्रधनुप्रभा। हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर्गोमाता। गुहजन्मभू। देवेशी दण्डनीतिस्था दहराकाशरूपिणी। प्रतिपन्मुख्यराकान्त तिथिमण्डलपूजिता। कलात्मिका कलानाथा काव्यालापविमोदिनी। सचामररमावाणी सव्यदक्षिणसेविता। आदिशक्तिरमेयात्मा परमा पावनाकृतिः। अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा। क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी। त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी। त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता। उमाशैलेन्द्रतनया गौरी गन्धर्वसेविता। विश्वगर्भा स्वर्णगर्भा अवरदा वागधीश्वरी। ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा। सर्ववेदान्त संवेद्या सत्यानन्दस्वरूपिणी। लोपामुद्रार्चिता लीलाक्लुप्त ब्रह्माण्डमण्डला। अदृश्या दृश्यरहिता विज्ञात्री वेद्यवर्जिता। योगिनी योगदा योग्या योगानन्दा युगन्धरा। इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी। सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी। अष्टमूर्तिरजा जेत्री लोकयात्रा विधायिनी। एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता। अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी। बृहदी ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया। भाषारूपा बृहत्सेना भावाभावविवर्जिता। सुखाराध्या शुभकरी शोभना सुलभागतिः। राजराजेश्वरी राज्यदायिनी राज्यवल्लभा। राजकृपा राजपीठ निवेशित निजाश्रिता। राज्यलक्ष्मीः कोशनाथा चतुरङ्ग बलेश्वरी। साम्राज्यदायिनी सत्यसन्धा सागरमेखला। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी। सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी। देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। सर्वोपाधि विनिर्मुक्ता सदाशिव पतिव्रता। सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी। कुलोत्तीर्णा भगाराध्या माया मधुमती मही। गणाम्बा गुह्। गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादि समाराध्या शिवज्ञानप्रदायिनी। चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायण प्रीता नन्दिविद्या नटेश्वरी। मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्यप्रिया लयकरी लज्जारम्भादिवन्दिता। भवदा वसुधा वृष्टिः पापारण्यदवानला दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा। भाग्याब्धिचन्द्रिका भक्तचित्तकेकि घनाघना रोगपर्वतदम्भोलिर्मृत्युदारुकुठारिका। महेश्वरी महाकाली महाग्रासा महाशना अपर्णा चण्डिका चण्डमुण्डा सुरनिषूदिनी। क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदात्री सुभगा त्रयम्बका त्रिगुणात्मिका। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। दुराराध्या दुराधर्षा पाटली कुसुमप्रिया महती मेरुनिलया मन्दार कुसुमप्रिया। वीराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी। मार्तण्डभैरवाराध्या मन्त्रिणी न्यस्तराज्यधूः त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा। सत्यज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामदुःकामरूपिणी। कलानिधिः काव्यकलारसज्ञा रसशेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। परञ्ज्योतिः परन्धाम परमाणु परात्परा पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी। भावज्ञा भवरोगघ्नी भवचक्रप्रवर्तिनी। छन्दसारा शास्त्रसारा मन्त्रसारा तलोदरी उदार कीर्तिरुद्धाम वैभवा वर्णरूपिणी। जन्म मृत्यु जरा तप्त जन विश्रान्तिदायिनी सर्वोपनिषदुद्घुष्टा शान्त्यतीत कलात्मिका। गम्भीरा गगनान्तस्था गर्भिता गानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्ध विग्रहा। कार्यकारण निर्मुक्ता कामकेलितरङ्गिता कनत्कनकताटङ्का लीला विग्रहधारिणी। अजाक्षय विनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी अन्तर्मुख समाराध्या बहिर्मुख सुदुर्लभा। त्रयी त्रिवर्गनिलया त्रिस्ता त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामा सुधासृतिः। संसार पङ्क निर्मग्न समुद्धरण पण्डिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी। धर्माधारा धनाध्यक्षा धनधान्य विवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनिनिलया कूटस्था कुलरूपिणी। वीरगोष्ठी प्रिया वीर नैष्कर्म्यानादरूपिणी विज्ञान कलना कल्या विदग्धा बैन्दवासना। तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदा शिवकुटुम्बिनी। सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीर समर्चिता। चैतन्यार्ध्य समाराध्या चैतन्य कुसुम प्रिया सदोदिता सदा तुष्टा तरुणादित्य पाटला। दक्षिणा दक्षिणाराध्या दरस्मेरमुखाम्बुजा कौलिनी केवलानर्ध्य कैवल्य पददायिनी। स्तोत्रप्रिया स्तुतिमती श्रुति संस्तुत वैभवा मनस्विनी मानवती महेशी मङ्गलाकृतिः। विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाधिशायिनी। पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी। धराधरसुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका। बन्धूककुसुमप्रख्या बालालीला विनोदिनी सुमङ्गली सुखकरी सुवेषाढ्या सुवासिनी। सुवासिन्यर्चन प्रीता शोभना शुद्धमानसा बिन्दुतर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका। दशमुद्रा समाराध्या त्रिपुरा शिवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेय स्वरूपिणी। योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा अनघाद्भुत चारित्रा वाञ्छितार्थप्रदायिनी। अभ्यासादिशयज्ञाता षडद्वातीतरूपिणी औव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका। बालगोपविदिदा सर्वानुल्लङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। ॐ रजताचल शृङ्गाग्र मध्यस्थायै नमो नमः। हिमाचल महावंश पावनायै नमो नमः। शङ्करार्धाङ्ग सौन्दर्य शरीरायै नमो नमः। लसन्मरगत स्वच्छ विग्रहायै नमो नमः। महातिशय सौन्दर्य लावण्यायै नमो नमः। शशाङ्क शेखर प्राणवल्लभायै नमो नमः। सदा पञ्चदशात्मैक्य स्वरूपायै नमो नमः। वज्रमाणिक्य कटक किरीटायै नमो नमः। कस्तूरी तिलकोद्भासि निटिलायै नमो नमः। भस्मरेखाङ्गितलसन्मस्तकायै नमो नमः। लसत्कनकताटङ्कयुगलायै नमो नमः। विकचाम्भोरुहदललोचनायै नमो नमः। शरच्छाम्बेय पुष्पाभनासिकायै नमो नमः। मणिदर्पण सङ्काश कपोलायै नमो नमः। ताम्बूलपूरित स्मेरवदनायै नमो नमः। सुपक्वदाडिमी बीजरदनायै नमो नमः। कम्बुपूग समच्छाय कन्धरायै नमो नमः। स्थूलमुक्ता फलोदार सुहारायै नमो नमः। गिरीशबद्धमाङ्गल्य माङ्गलायै नमो नमः। पद्मपाशाङ्कुशल सत्कराब्जायै नमो नमः। पद्मकैरवमन्दार सुमालिन्यै नमो नमः। सुवर्णकुम्भयुग्माभ सुकुचायै नमो नमः। रमणीय चतुर्बाहु संयुक्तायै नमो नमः। कनकाङ्गद केयूर भूषितायै नमो नमः। बृहत्सौवर्ण सौन्दर्य वसनायै नमो नमः। बृहन्नितम्ब विलसद्रचनायै नमो नमः। सौभाग्यजात शृङ्गार मध्यमायै नमो नमः। दिव्यभूषण सन्दोह रञ्जितायै नमो नमः। पारिजात गुणाधिक्य पदाब्जायै नमो नमः। सुपद्मराग सङ्काश चरणायै नमो नमः। कामकोटि महापद्मपीठस्थायै नमो नमः। श्रीकण्ठनेत्र कुमुद चन्द्रिकायै नमो नमः। सचामर रमावाणी बीजितायै नमो नमः। भक्तरक्षण दाक्षिण्य कटाक्षायै नमो नमः। भूदेशालिङ्गनोद्भूत पुलकाङ्ग्यै नमो नमः। अनङ्ग जनकापाङ्ग वीक्षणायै नमो नमः। ब्रह्मोपेन्द्र शिरोरत्न रञ्जितायै नमो नमः। शचीमुख्यामरवधू सेवितायै नमो नमः। लीलाकल्पित ब्रह्माण्ड मण्डलायै नमो नमः। अमृतादि महाशक्ति संवृतायै नमो नमः। एकातपत्र साम्राज्यदायिकायै नमो नमः। सनकादि समाराध्य पादुकायै नमो नमः। देवर्षिभिस्तूयमान वैभवायै नमो नमः। कलशोद्भव दुर्वास पूजितायै नमो नमः। मत्ते भवत्र षड्वक्त्र वत्सलायै नमो नमः। चक्रराज महायन्त्र मध्यवर्त्यै नमो नमः। चिदग्निकुण्ड सम्भूत सुदेहायै नमो नमः। शशाङ्कखण्ड संयुक्त मुकुटायै नमो नमः। मत्तहंस वधूमन्द गमनायै नमो नमः। वन्दारुजन सन्दोह वन्दितायै नमो नमः। अन्तर्मुख जनानन्द फलदायै नमो नमः। पतिव्रताङ्गनाभीष्ट फलदायै नमो नमः। अव्याज करुणापूर पूरितायै नमो नमः। निरञ्जन चिदानन्द संयुक्तायै नमो नमः। सहस्र सूर्य संयुक्त प्रकाशायै नमो नमः। रत्न चिन्तामणि गृह मध्यस्थायै नमो नमः। हानि वृद्धि गुणाधिक्य रहितायै नमो नमः। महापद्माटवी मध्य निवासायै नमो नमः। जाग्रत् स्वप्न सुषुप्तीनां साक्षिभूत्यै नमो नमः। महापापौघ पापानां विनाशिन्यै नमो नमः। दुष्टभीति महाभीति भञ्जनायै नमो नमः। समस्त देवदनुज प्रेरकायै नमो नमः। समस्त हृदयाम्भोज निलयायै नमो नमः। अनाहत महापद्म मन्दिरायै नमो नमः। सहस्रार सरोजात वासितायै नमो नमः। पुनरावृत्तिरहित पुरस्थायै नमो नमः। वाणी गायत्री सावित्री सन्नुतायै नमो नमः। नीलारमाभूसम्पूज्य पदाब्जायै नमो नमः। लोपामुद्रार्चित श्रीमच्छरणायै नमो नमः। सहस्ररति सौन्दर्य शरीरायै नमो नमः। भावना मात्र सन्तुष्ट हृदयायै नमो नमः। नत सम्पूर्ण विज्ञान सिद्धितायै नमो नमः। त्रिलोचन कृतोल्लास फलदायै नमो नमः। श्रीसुधाब्धिमणिद्वीप मध्यगायै नमो नमः। दक्षाध्वर विनिर्भेद साधनायै नमो नमः। श्रीनाथ सोदरीभूत शोभितायै नमो नमः। चन्द्रशेखर भक्तार्ति भञ्जनायै नमो नमः। सर्वोपाधि विनिर्मुक्त चैतन्यायै नमो नमः। नाम पारायणाभीष्ट फलदायै नमो नमः। सृष्टिस्थिति तिरोधान सङ्कल्पायै नमो नमः। श्री षोडशाक्षरी मन्त्र मध्यगायै नमो नमः। अनाद्यन्त स्वयंभूत दिव्यमूर्त्यै नमो नमः। दहंस परिमुख्या वियोगायै नमो नमः। मातृमण्डल संयुक्त ललितायै नमो नमः। भण्ड दैत्य महासत्त्वनाशनायै नमो नमः। क्रूरभण्ड शिरश्छेद निपुणायै नमो नमः। दात्रच्युत सुराधीश सुखदायै नमो नमः। चण्डमुण्ड निशुम्भादि खण्डनायै नमो नमः। रक्ताक्ष रक्तजिह्वादि शिक्षणायै नमो नमः। महिषासुर दुर्वीर्य निग्रहायै नमो नमः। अभ्रकेश महोत्साह कारणायै नमो नमः। महेशयुक्त नटन तत्परायै नमो नमः। निज भर्तृमुखाम्बोज चिन्तनायै नमो नमः। वृषभध्वज विज्ञान भावनायै नमो नमः। जन्म मृत्यु जरा रोग भञ्जनायै नमो नमः। विदेह मुक्ति विज्ञान सिद्धिदायै नमो नमः। कामक्रोधाधि षड्वर्ग नाशनायै नमो नमः। राजराजार्चित पद सरोजायै नमो नमः। सर्ववेदान्त सिद्धान्त सुतत्वायै नमो नमः। श्रीवीरभक्त विज्ञान निधानायै नमो नमः। अशेष दुष्टदनुज सूदनायै नमो नमः। साक्षात् श्री दक्षिणामूर्ति मनोज्ञायै नमो नमः। हयमेधाग्र सम्पूज्य महिमायै नमो नमः। दक्ष प्रजापति सुता वेषाढ्यायै नमो नमः। सुमबाणेक्षुकोदण्ड मण्डितायै नमो नमः। नित्य यौवन माङ्गल्य मङ्गलायै नमो नमः। महादेव समायुक्त महादेव्यै नमो नमः। चतुर्विंशति तत्त्वैकस्वरूपायै नमो नमः।